ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे तत्र सर्वादौ वयं शरोचि इति सूत्रगतं विचारं कृतवन्तः। यद्यपि अस्य सूत्रस्य सूत्रार्थादिकम् अस्माभिः विगतपाठे एव दृष्टं, परन्तु गतपाठे तावत् तत्र अत्र सूत्रव्याख्यायां नाम बालमनोरमाव्याख्यायां तत्र केचन विचाराः उक्ताः। नाम न च सत्यपि द्वित्वे झरोझरिसवर्णे इति लोपादेव एकषकाररूपसिद्धिः भवितुम् अर्हति। अतः शरोचि इति सूत्रं व्यर्थं। कुतः? लोपस्य वैकल्पिकत्वात् इति भावः। न अयं यः लोपः वर्तते सः विकल्पेन प्रवर्तते। अतः तदनन्तरं प्रियचतुर् इति शब्दस्य प्रियाः चत्वारः यस्य इति विग्रहे प्रियचतुर् इति शब्दः अस्माभिः दृष्टः, तस्य रूपाणि अपि साधितानि। तत्र विशेषः अपि दृष्टः प्रियचतुराम् इत्यादिषु। प्रधाने तु प्रियचतुर्णाम् इत्येव भवति, नाम गौणत्वे सति प्रियचतुराम् इत्येव। तदनन्तरं रेफान्ताः शब्दाः पठिताः। तदनन्तरं लान्ताः अर्थात् लकारान्ताः शब्दाः अस्माभिः आरब्धाः। लकारान्तेषु तत्र कमल् इति रूपम् अस्माभिः दृष्टं। ततः तत्र कमलौ कमलः इत्यादीनि रूपाणि तत्र साधितानि। तत्र विशेषः सामान्येन न दृष्टः। तदनन्तरं मोनोधातुः अर्थात् मकारान्ताः शब्दाः अस्माभिः विचारिताः। मकारान्तेषु शब्देषु यः विशेषः भवति तद्विषये तत्र दृष्टं। तत्र मकारान्तत्वेन प्र उपसर्गपूर्वकात् शमु इति धातोः क्विपि सति प्रशाम इति, शम् इत्यत्र शकारोत्तरवर्ती यः अकारः वर्तते तस्य च दीर्घे सति प्रशाम इति रूपं नाम शब्दः मूलशब्दः इति एषः सिद्धः भवति। अस्य शब्दस्य तत्र अस्माभिः रूपाणि दृष्टानि, निर्मीयमाणानि वर्तन्ते। नैव दृष्टानि सत्यं। गतपाठे अस्य विचारः सम्पन्नः। तत्र मोनोधातोः इति सूत्रं पठितं। मान्तस्य धातोः नः स्यात् पदान्ते इति तत्र उक्तं। नत्वस्य असिद्धत्वान् न लोपो न इति च तत्र प्रतिपादितं। प्रशाम्यति इति प्रशान् अर्थात् प्रथमाविभक्तेः एकवचने मोनोधातोः इत्यस्य प्रवृत्त्या प्रशान् इति रूपं सिद्ध्यत्येव। तदनन्तरं प्रशामौ प्रशामः प्रशान्भ्याम् इत्यादीनि अन्यानि अपि रूपाणि तत्र दृष्टानि इति। एकः मकारान्तः शब्दः अस्माभिः तत्र आदौ पठितः। अपरः मकारान्तः शब्दः तत्र आरब्धः साधयितुं किम् इति पुल्लिङ्गे। तत्र किं सु इत्यवस्थायां किमः कः इति सूत्रम् अस्माभिः पठितं। तस्य सूत्रस्य अर्थोऽपि दृष्टः। किमः कः स्यात् विभक्तौ। अस्य अर्थावगमनानन्तरं तत्र कश्चन पूर्वपक्षः उपस्थापितः दृष्टः अस्माभिः। गतपाठस्य अन्ते सा पङ्क्तिः यस्यां पूर्वपक्षः सन्निहितः वर्तते, सा पङ्क्तिः अस्माभिः पठिता। तत्र उक्तं ननु इमः इत्येव सूत्र्यताम्।
त्यदादिनामः इत्यनुवृत्तौ त्यदादिनाम् इमः अकारः स्यात् इत्यर्थलाभात्। एवं खलु? नाम इमः इत्येव सूत्रं यदि करोति तर्हि त्यदादिषु ये शब्दाः येषु इम् इति दृश्यते तेषाम् इम् इत्यस्य स्थाने एव अकारादेशः भवतु। तादृशः किम् इत्येव तत्र वर्तते मुख्यतया दृश्यमानः। तस्य अकारादेशः यदि जातः तर्हि क अ क इति तत्र भविष्यति। ततः सुप्रत्यये सति तस्य ऋत्वविसर्गादिकं कृत्वा कः इति प्रयोगः साधयितुं शक्यते एव खलु। कुतः तत्र किमः कः इति एतावत् गौरवं कर्तव्यम् इति कश्चन पक्षः अस्माभिः गते पाठे श्रुतः। पूर्वपक्षः, यद्यपि अस्य निराकरणम् अधुना अस्माभिः अत्र पठिष्यते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं दशमः पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्य प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य 11 पाठः अस्माकं क्रमे अग्रे अत्र भवति आरब्धः। तत्र किमः कः इति सूत्रविषये यः पूर्वपक्षः स्थापितः सः अस्माकं स्पष्टः एव अस्ति। अग्रे कथयति द्विपर्यन्तानाम् इति तु न सम्बध्यते इति। नाम द्विपर्यन्तानामेवेष्टिः, त्यदादिषु द्विपर्यन्ताः एव ग्राह्याः इति पूर्वमुक्तं खलु। तस्य तु अत्र सम्बन्धः नास्ति। कुतः? द्विपर्यन्तेषु त्यदादिषु इमो सम्भवात्। द्विपर्यन्ताः ये सन्ति त्यदादयः तत्र इम् नान्तर्भवति। इमः तत्र असम्भवः वर्तते। एवं खलु। यदि इमः इति सूत्रं क्रियते तर्हि सूत्रारम्भसामर्थ्यात् त्यदादिगणात् बहिर्भूतः किं शब्दः अपि तत्र तदाद्यत्वं कर्तुं गृहीतः भविष्यति इति भावः। अतः तत्र द्विपर्यन्तानाम् इत्यस्य सम्बन्धस्य प्रयोजनम् अथवा तस्य सम्बन्धः एव अत्र न भविष्यति यदि इमः इति सूत्रारम्भं करिष्यन्ति। त्यदादिनामः इत्यनेन इम् इत्यस्य स्थाने अत्वे कृते तत्र क इति शब्दस्वरूपं पुल्लिङ्गे उपलब्धं भविष्यत्येव इति कथयति। एवञ्च किं शब्दे इमः इत्यस्य स्थाने अकारे सति कः इति अदन्तत्वं सिद्ध्यति। क इति अदन्तत्वं सिद्ध्यति। न अकारान्तशब्दः क इति एषः तत्र सिद्धो भवति इति भावः। ततः कथयति न च अलोन्त्यस्य इति किं शब्दे इमो मकारस्य एव अकारः स्यात्। कश्चन वदेत् भोः इमः इति यदि कुर्यामः वयं सूत्रं तर्हि किं तत्र अलोन्त्यस्य इति परिभाषा नोपतिष्ठेत वा? षष्ठीनिर्दिष्टस्य अन्त्यस्य आल आदेशः स्यात् इति खलु उच्यते। अतः इमः यः मकारः तस्य एव अकारः भविष्यति। इम् इति समग्रस्य स्थाने तु अकारः न स्यात् कथयति। ततश्च इकारस्य यणि एवं खलु कि अ इकारस्तु तथैव स्थितः मकारस्यैव इकारः जातः कि अ यण भविष्यति क्या इति स्यादिति वाच्यं। तर्हि कः इति रूपं न स्यात् क्यः इति अनिष्टं रूपं स्यात् इति न वाच्यम् इति उक्तं वर्तते। अधुना पूर्वपक्षी पुनः उत्थितः वर्तते। पुनः तस्य कृते परन्तु उक्तं वर्तते इति न च त्वया वक्तव्यम् इति। कुतः न वक्तव्यं कथयति। नानर्थके लोन्त्यविधिरनभ्यासविकारे इति निषेधेन अलोन्त्यपरिभाषायाः अप्रवृत्तौ इमः
कृत्सनस्य स्थाने अकारे सति क इत्यस्य सिद्धेरित्यत आह। तत्र एका परिभाषा वर्तते। नानर्थके लोऽन्त्यविधिरनभ्यासविकारे अचिरेण एव अस्माभिः अस्मिन्नेव प्रकरणे पश्यन्तु अग्रे इदमोमः इति सूत्रमस्ति खलु। तदनन्तरं किमस्ति इदोयि पुंसि, तदनन्तरं किमस्ति दश्च, तदनन्तरम् अनाप्यकः, तदनन्तरं हलिलोपः। हलिलोपः इत्यत्र पश्यन्तु, तत्र मूले एव एषा परिभाषा उक्ता वर्तते का नानर्थके लोऽन्त्यविधिरनभ्यासविकारे। अस्याः परिभाषायाः पठनं करिष्यते अग्रे विस्तरेण वयं पठिष्यामः, परन्तु सद्यः अत्र एतां परिभाषाम् अस्याः पङ्क्तेः समन्वयनाय अहं किञ्चित् सामान्येन कथयामि, सरलतया कथयितुं यत्नं करोमि। सरला एव अस्ति, क्लेशो नास्ति। यदि सद्यः एषा पङ्क्तिः पूर्णतया अवगता नापि स्यात् तर्हि मया अधुनैव तत्र हलिलोपः इति सूत्रे एषा परिभाषा पठिता इत्युक्तं, तदा तत्र यदा वयं पठित्वा एतां परिभाषां सिद्धाः भविष्यामः तदा अत्रत्यां पङ्क्तिं वयं पुनः यदि पश्यामः तर्हि पूर्णतया अत्र अवगमनं भविष्यति। तथापि अत्र पङ्क्तिः उपस्थिता इति कृत्वा वदामि कथयति ततश्च इकारस्य यणिक्य इति स्यादिति वाच्यं, नाम इति न वाच्यं, न च इत्यत्र अन्वयः वर्तते। अग्रे कथयति नानर्थके लोऽन्त्यविधिरनभ्यासविकारे इति निषेधेन अलोन्त्यपरिभाषायाः अप्रवृत्तौ इमः कृत्सनस्य स्थाने अकारे सति क इति आदेशः स्यात्। अर्थात् न अनर्थके अलोन्त्यविधिः, पश्यन्तु, नाम अलोन्त्यविधिः यः वर्तते सः अनर्थके न प्रवर्तते, सार्थके एव प्रवर्तते। अर्थात् तत्र किम् इत्यस्य इम् इति एकः भागः यः वर्तते तस्य इम् इत्यस्यापि, नाम इम् यः भागः वर्तते सः अनर्थकः वर्तते, तस्य यः कोऽपि अर्थः नास्ति। अर्थः कस्य वर्तते इति चेत् किम् इत्यस्य तु तत्र अर्थः भवत्येव। किम् इति अर्थवत्त्वं भजते। प्रष्टव्यार्थे किं शब्दः कै इति धातोः डिमि प्रत्यये परतः सिद्ध्यति इति तत्तु युज्यते। परन्तु किम् इत्यस्य एकः भागः इम् इति सः अनर्थकः, अतः अनर्थके अलोन्त्यविधिः न प्रवर्तते इति अनया परिभाषया उच्यते। तर्हि अस्याः परिभाषायाः प्रवृत्त्या प्रकृते इमः इति सूत्रं यदि करिष्यामः तर्हि समग्रस्य इम् इत्यस्य स्थाने अ इति आदेशः भविष्यति। किम् इम् इत्यस्य अनर्थकस्य यः अन्त्यः मकारः तस्य स्थाने अयम् आदेशो न भविष्यति इति भावः। समीचीनम्। अतः भवता अत्र इमः इत्येव सूत्रं कर्तव्यं। किमः कः इति तु वृथा भवान् गौरवे पतितः इति पूर्वपक्षी सूत्रकारं कथयति, परन्तु तथा नास्ति। अत्र विशिष्टं प्रयोजनं पुरस्कृत्य सूत्रकारेण किमः कः इति आरब्धं वर्तते। तत्र तस्य प्रयोजनं वर्तते। समीचीनं। तदेव कथयति, तदेव अग्रे उच्यमानं वर्तते। अकारे सति कः इति सिद्धेः इत्यत आह अकच् सहितस्येति मूले पश्यामः।
अकत्सहितस्यापि अयम् आदेशः इति। किमः क इति यः आदेशः वर्तते सः अकच सहितस्यापि भवतु। एतदर्थं किमः कः इति सूत्रम् आरब्धं वर्तते। अन्यथा इमः इत्यनेन एव सिद्धिः स्यात् इति किं सूत्रकारौ न जानाति वा? परन्तु अकच सहितस्यापि क इत्येव आदेशः तत्र विवक्षितः अथवा अपेक्षितः वर्तते वाङ्मये। तथा नाम अकत्सहितस्य अपि कः कौ कान् इत्यादीनि एव रूपाणि भवन्ति इति दर्शनात्। ककं ककौ ककान् इत्यादीनि रूपाणि तु न भवन्ति इति भावः। तदेव अग्रे कथयन् अस्ति। त्यदादेः इमः अकारविधौ नाम इमः इत्येव यदि सूत्रं कुर्मः ततः त्यदादिनामः इत्यस्मात् त्यदादेः इत्यपि तत्र अनुवर्तते इति यदि कथयामः। कथयति त्यदादेः इमः अकारविधौ नाम अकारविधिः अत्र यदि कृतः अव्ययसर्वनाम्नामकच प्राक्टेः इति किं शब्दस्य अकचि कृते ककिम् इति स्थिते अकारविधानात् पूर्वम् अव्ययसर्वनाम्नामकच प्राक्टेः इत्यनेन किं शब्दस्य अकच् क्रियते। स च टेः पूर्वं भवति। क अक इं ककिं सम्यक् कथयति इति स्थिते इमः अकारे इदानीम् इं यः वर्तते तस्य अकारः क्रियते। किम् अवशिष्यते? कक अ कथयति कृते कक इति रूपं स्यात्। प्रथमाविभक्तेः एकवचने ककः इति अनिष्टं रूपं स्यात्। किमः कः इत्युक्तौ तु किमः कः इति यदि कथयामः साकच् कस्यापि किं शब्दस्य तर्हि अकच् यः अस्ति सः यदा विधीयते कथयति तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायेन। अकच् तन्मध्ये पतितः अधुना किं शब्दस्य मध्ये वर्तते। पूर्वमपि आसीत् परन्तु तन्मध्ये पतितः इति कृत्वा न्यायेन किं शब्दत्वात् तस्य नाम अकच् सहितः अपि सः किं शब्दः एव वर्तते। अकच् रहितः किं शब्दात् भिन्नः अस्ति इति न मन्यते। कुतः? तन्मध्ये पतितस्तद्ग्रहणेन गृह्यते इति न्यायः तत्र प्रमाणं भवति। कथयति इति न्यायेन किं शब्दत्वात् तस्य कादेशे सति किं शब्दत्वात् तस्य कादेशः भवति। अतः कादेशे सति क इत्येव रूपं सिद्ध्यति इति भावः। यतः अकच् सहितः अपि कः इत्येव प्रयोगः अपेक्षितः। अकच् रहितः अपि कः इत्येव प्रयोगः अपेक्षितः। इमादेशः तु यदि कृतः तर्हि अकचं कृत्वा ककिम् इत्यत्र इम् इत्यस्य अकारादेशानन्तरं कक कक ततः विभक्तिकार्ये कृते ककः इत्यादीनि अनिष्टानि रूपाणि स्युः इत्यर्थः। समीचीनम्। कथयति अग्रे अत्र त्यदादीनाम् इति अनुवर्त्य त्यदादीनाम् इत्यस्य अनुवृत्तिं कृत्वा वचनविपरिणामेन त्यदादेः किमः कः इति व्याख्येयं। नाम सूत्रस्य अर्थः मूले कथं कृतः किमः कः स्याद् विभक्तौ इति। परन्तु प्रकृते सूत्रार्थः कथं वक्तव्यः नाम कर्तव्यः वस्तुतः कथं सूत्रार्थः किं नाम त्यदादिनामः इत्यतः त्यदादिनाम् इति अनुवर्तनीयं सम्यक् वचनविपरिणामेन। नाम तत्र पञ्चम्यन्तं वर्तते अत्र षष्ठ्यन्ततया वा विपरिणामः कर्तव्यः। तदा किं वक्तव्यं त्यदादेः किमः कः नाम त्यदादिषु भवति यः किं तस्य क इति स्यात् इति। कुतः कथयति अतः सर्वाद्यन्तरगणकार्यत्वात् उपसर्जनत्वे कादेशो न भवति इति। नाम सर्वादिगणे पठितत्वात् एवं खलु तत्र कार्यत्वात् उपसर्जनत्वे कादेशो न भवति। नाम उपसर्जनत्वं यदा अस्य किं शब्दस्य भवति तदा अस्य स्थाने कादेशः
न भवति इति भावः। एवञ्च अस्तु अस्तु न परन्तु व्याख्यात्रा उपसर्जनत्वस्य चर्चा तु कृता, परन्तु उपसर्जनत्वस्य उदाहरणं न दत्तं। कथम् उदाहरणं भवितुमर्हति? प्रियं किं यस्य, प्रिय किम् इत्येव तर्हि उदाहरणं स्यात् तत्र, यतोहि तत्र किं शब्दस्य उपसर्जनत्वं वर्तते। तदेव तर्हि अत्र प्रिय किं नाम प्रियः कः यस्य इति किमपि बहुव्रीहौ यत्र अथवा तादृशः बहुव्रीहिः उदाहर्तव्यः यस्मिन् तत्र किं शब्दः उपसर्जनभूतः भवति। उपसर्जनं नाम गौणं, तच्च संज्ञोपसर्जनीभूतास्तुनस्रवादयः इत्यत्र अस्माभिः पठितमेव वर्तते। अतः अत्र कश्चन विचारः अयम् उक्तः व्याख्यात्रा, परन्तु एवम् उक्ते सति उदाहरणमपि यदि बोधयति स्म तर्हि अत्र सौकर्यं भवति स्म। तथापि मया यावच्छक्यं प्रसङ्गानुरोधेन किञ्चन उदाहरणमादाय अत्र अनयोः द्वयोः पङ्क्त्योः समन्वयनाय यत्तं विशिष्टं चिन्तनं तु भवन्तः अपि श्रोतारः अत्र करिष्यन्त्येव। अग्रे कथयति, एवञ्च विभक्त्युत्पत्तौ कादेशे सर्वशब्दवत् रूपाणि इत्याह। नाम कादेशः यदा भवति, नाम विभक्ति परतः यदा भवति, स्वादयः विभक्तयः यदा परतः भवन्ति, सुवौजस् इत्यादयः, तदा तत्र किम् इत्यस्य स्थाने क इति आदेशः भवति। अतः कः कौ इत्यादीनि रूपाणि भवन्ति। कः कौके, कं कौकान्, सम्यक् रामशब्दवदेव रूपाणि अत्र इदानीं सम्पत्स्यन्ते, नैव सर्वशब्दवत्, एवं खलु। तृतीयायां केन काभ्यां कैः, ततः कस्मै काभ्यां केभ्यः, कस्मात् काभ्यां केभ्यः, कस्य कयोः केषु, अनैव षष्ठी कस्य कयोः केषां, षष्ठ्यां कस्मिन् कयोः केषु, सर्वशब्दवत् रूपाणि। तद्वदेव अन्यानि सूत्राणि अत्र प्रयुक्तानि भविष्यन्ति। अग्रे व्याख्यात्रा अत्र केचन विचाराः उपस्थाप्यमानाः सन्ति, तान् पश्यामः। कथयति, मारुते वेधसि ब्रध्ने, मारुते वेधसि ब्रध्ने पुंसि कः कं शिरोम्बुनो इत्यमरः इति कथयति। तत्र कशब्दः मध्ये कः अपि च कम् एवं रीत्या श्रूयते किल। कथयति, तत्र कशब्दः किं शब्दत्वाभावात्, कशब्दस्य किं शब्दत्वाभावात् न सर्वनामत्वम् इति। मारुते वेदसि ब्रध्ने पुंसि कः कं शिरोम्बुनौ, नाम क इति शब्दः यः वर्तते सः पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति इति कर्तुं तत्र कः कम् इति उक्तं वर्तते। परन्तु प्रकृते यः क इति शब्दः वर्तते सः किं शब्दात् लब्धः क इति शब्दः नास्ति। यतः पुल्लिङ्गे तु अस्तु अङ्गीकुर्मः कः इति श्रूयते, नपुंसकलिङ्गे कम् इति प्रथमाविभक्तेः एकवचने सूत्रां श्रूयते, तत्र तु किम् इत्येव भवति। परन्तु अत्र उभयत्रापि क इति अकारान्तः पृथगेव कश्चन शब्दः इति उच्यते। कथयति, तत्र क शब्दस्य किं शब्दत्वाभावात् न सर्वनामत्वं, नाम सर्वनामत्वं तस्य न भवति। अतः सर्वनाम संज्ञाम् आश्रित्य यानि कार्याणि सम्भवन्ति तान्यपि अत्र न प्रवर्तन्ते इति भावः। कथयति, वेधसि तु किं शब्दोऽप्यस्ति, नाम वेधसः अर्थे एषः किम् इति शब्दः अपि प्रयुज्यते। सम्यक्।
तत्र वेधस् शब्दस्य अर्थः कः भवति चेत् तत्र कथयति कोशकारः वेधने अथवा उन्माने एतादृशेषु अर्थेषु वेधशब्दः प्रयुज्यते। इदानीं वेधनमपि किं भवति अथवा उन्मानं किं भवति इति ज्ञानाय कोशः एव अस्माभिः द्रष्टव्यः। अस्तु, कथयति वेधसी तु किं शब्दः अपि अस्ति, कथयति तस्य सर्वनामत्वम् अस्ति नास्ति इति पक्षद्वयम्। नाम वेधसी यः किं शब्दः प्रयुज्यते तस्य सर्वनामत्वम् अस्ति इति एकः पक्षः, नास्ति इति अपरः पक्षः, इति पक्षद्वयं कस्येति इति सूत्रे भाष्ये स्थितं। नाम तत्र भाष्ये एतत् पक्षद्वयं स्थितं वर्तते। ततः तत्र भाष्यस्य एव पङ्क्तयः साक्षात् तत्र उद्धृत्य लिखन्नस्ति व्याख्याता। कथयति कायं हविः इत्यत्र यदि किमः कादेशः यदि वा शब्दान्तरं कायम् इत्यत्र उभयथापि कस्मा अनुब्रूहि इति भवितव्यं, कस्मै अनुब्रूहि इति भवितव्यं। सर्वस्य सर्वनामसंज्ञा सर्वश्च प्रजापतिः प्रजापतिश्च कः अपर आह उभयथापि कायान् अनुब्रूहि इत्येव संज्ञैषा तत्र भवतः एषा संज्ञा। कश्चन वर्तते, कस्मिंश्चित् प्रसङ्गे इदम् उक्तं वर्तते, अत्र पूर्वप्रसङ्गः कः अपरप्रसङ्गः कः पौर्वापर्यं किम् अस्ति इति विज्ञानाय तु तत्र कस्येति इति सूत्रगतं भाष्यम् एव द्रष्टव्यं भवति। तर्हि तत्र तदेव कायं हविः इत्यत्र कश्चन विचारः अत्र उक्तः वर्तते। किमः कायं कवि इत्यत्र यदि किमः कादेशः यदि स्यात्, यदि वा शब्दान्तरम् अथवा अन्यः शब्दः यदि कश्चन स्यात्, उभयथापि कस्मा अनुब्रूहि इति भवितव्यम्। तर्हि कायम् इति अस्ति वा काय इति अस्ति इत्यपि मम संशयः जायते। यतोहि कस्मा इति अग्रे उच्यमानं वर्तते भाष्यकारेण, अतः अत्रत्यः पाठः अपि सम्यक्तया द्रष्टव्यः स्यात्। परन्तु हविः इत्यस्य विशेषणत्वं चेत् कायम् इत्येव स्यात्। अतः कः प्रसङ्गः इति भाष्यमेव अत्र द्रष्टव्यं। परन्तु व्याख्यात्रा वेदशब्दस्य या चर्चा, नाम वेदार्थे किं शब्दः भवति इति यदुक्तं वर्तते तदर्थं किं शब्दः इति यः प्रयुज्यमानः वर्तते तस्य सर्वनामसंज्ञा भवत्यपि नापि भवति इति भाष्ये आभिः पङ्क्तिभिः तत्र विषयः उक्तः अस्ति इति एतावदेव उक्तम्। आसां पङ्क्तीनां व्याख्यानं तु अपेक्ष्यते। अस्य आसां पङ्क्तीनां व्याख्यानाय तु भाष्यं क्रमेण अध्येतव्यम्, अपि च तत्रत्याः व्याख्यातारः अपि अस्माभिः द्रष्टव्याः, भर्तृहरिकय्यटनागेशादयः। तदा एव आसां पङ्क्तीनां तत्र पूर्णतया स्पष्टता अपि स्यात्। न अधुनापि भाष्यम् उद्घाट्य स्पष्टतां कर्तुं शक्यते, परन्तु कस्येत् इत्यस्य सूत्रस्य एव विचारः अत्र मुख्यतया आरब्धः स्यात्। अतः प्रकृते सद्यः अत्र विस्तरेण न कथयन् अग्रे अहं सरामि। भवतु। तर्हि किं शब्दसम्बद्धः विचारः परिसम्पन्नः अत्र भवति। ततः अग्रे कथयति अथ इदं शब्दे विशेषमाह। इदम् इति शब्दः वर्तते। तच्छब्दसन्दर्भे अत्र विशेषं कथयति। कं विशेषं कथयति? इदमोमः इति। इदानीं मकारान्तेषु एव अग्रिमः शब्दः यः इदं वर्तते, तन्निमित्तम् इदं सूत्रम् अधुना अत्र उच्यमानं वर्तते।
सम्यक् तत्र इदमः इति एकं पदं भवति, मः इति च अपरं पदं भवति। तत्र तदोस्सस्सावनन्त्ययोः इत्यस्मात् सौ इति अनुवर्तते इति कथयति व्याख्याता। नाम ततः ततः पूर्वं सूत्रार्थं प्रति इङ्गितं करोति। किम् उक्त्वा साविति मूले पश्यामः। इदमो मस्य मः स्यात् सौ परे। नाम इदम् इत्यस्य यः म इति वर्णः वर्तते तस्य स्थाने मकारादेशः एव भवति कदा यदा परतः सुप्रत्ययः भवति तदा। तर्हि सौ इति कुतः अनुवृत्तं तद् कथयन्नस्ति व्याख्याता। तदौस्सस्सावनन्त्ययोः इति सूत्रं पठिष्यते अग्रे अस्माभिः अचिरेण। अत्रैव प्रकरणे कथयति इत्यतः तदनुवृत्तेरिति भावः। नाम अस्मात् सूत्रात् तस्य अनुवर्तनं भवति अतः। कथयति अलोन्त्यस्य इति अन्त्यस्य मस्य मः। अलोन्त्यस्य इति परिभाषया यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। यस्य स्थाने आदेशः उक्तः तस्य अन्त्यस्य भवतु इति उच्यते। अतः इदम् इत्यस्मिन् शब्दे अन्तिमः यः मकारः तस्य मकारस्य स्थाने एव एषः म इति आदेशः भवति। मः इत्यत्र अकारः उच्चारणार्थकः भवति इति तु स्मर्तव्यं। तत्र म तथैव तिष्ठति। न म इति व्यञ्जनमात्रम् अत्र स्वीक्रियते इति। कथयति ननु मस्य मविधिर्व्यर्थः। एवं किल। इदम् इत्यत्र तु आदौ एव मकारः अस्ति, पुनः तस्य मकारस्य पुनः मकारविधानम् एव इति किमर्थं? व्यर्थं खलु, निष्प्रयोजकं, प्रयोजनमेव नास्ति इत्यत आह। अतः कथयति किमाह त्यदाद्यत्वापवादः इति। एवं किल, मूले उक्तं खलु त्यदाद्यत्वापवादः, अर्थात् त्यदादिनामः इत्यनेन सूत्रेण इदम् इत्यस्य मकारस्य स्थाने अकारादेशः प्राप्यमाणः भवति। सः तु नापेक्षितः। एवं किल, यतोहि अपेक्षितं रूपं यत् साधनीयम् अस्ति अस्माभिः तत्र अयम् इति तस्य सिद्धिः न स्यात्। अयमी अर्थात् अयम् इति प्रयोगे मकारः अपेक्षितः। एवं किल, तर्हि यदि अत्र अयं मकारः न स्यात् अन्ते, तर्हि कथम् अयम् इति प्रयोगः सिद्ध्यति? अतः त्यदादिनामः इत्यनेन अस्य मकारस्य मकारादेशः न भवतु, तस्य बाधः भवतु। अतः अस्य मकारस्य मकारविधानं कृतं। मकारस्य मकारविधानसामर्थ्यात् तु त्यदादिनामः इत्यस्य अत्र प्रवृत्तिरेव न भवति, यतः तस्य बाधं कृत्वा अत्र मकारस्य मकारादेशः एव प्रवर्तते। अकारादेशः अत्र बाधितो भवति इति भावः। समीचीनं। तर्हि किं लब्धम् एतावता? एतावता सा एव मूलस्थितिः वर्तते। का? इदं स इति स्थिते। नाम इदम् इत्यत्र यः मकारः वर्तते तस्य नाम मकारात् परतः सुप्रत्ययः, नाम इदमिति शब्दात् सुप्रत्ययः परतः भवति, तदा इदं स इति स्थितिः अस्माकं सविधे उपलब्धा भवति। कथयति इतः अग्रे अत्र अग्रिमं कार्यम् अस्माभिः द्रष्टव्यं वर्तते। तच्च अग्रिमं कार्यं भवति एवं। तत्र सूत्रम् उच्यते। सूत्रं वर्तते इत्थम् इदोय पुंसि इत्यस्ति। सूत्रे प्रथमं पदं भवति इदः,
षष्ठ्यन्तमिदं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। ऐ ऐ इति प्रथमान्तं भवति। पुंसि पुंसि इति सप्तम्यन्तं भवति। आहत्य सूत्रे त्रीणि पदानि भवन्ति। व्याख्याता कथयति इदमः इति स्थानषष्ठी, क्षन्तव्यः, इदः इति स्थानषष्ठी। इदः इति इद इति शब्दस्य इदः इति यत् षष्ठ्यन्तं दृश्यते तत्र सा स्थानषष्ठी वर्तते, अर्थात् षष्ठीस्थाने योगः इत्यस्य विषयः अत्र भवति इति भावः। किं किम् अनुवर्तते तत् कथयति। इदमः इत्यनुवर्तते, अर्थात् कुतः अनुवर्तते, इदमो मः इत्यस्मात् सूत्रात् अनुवर्तते। यतः साक्षात् अस्मिन्नेव क्रमे साक्षात् प्राक्तनं तु नास्ति, परन्तु 11शततमं सूत्रमिदं भवति, 800तमं च इदमो मः इति भवति। सम्यक् कथयति अवयवषष्ठ्येषा, एषा अवयवषष्ठी वर्तते। या इदमः इति यदनुवर्तते तत्र अवयवषष्ठी, सा स्थानषष्ठी नास्ति। इदः इति तु स्थानषष्ठी वर्तते इति अत्र स्मर्तव्यम्। सम्यक् अग्रे यः सौ इत्यतः सौ इत्यनुवर्तते, सूत्रमेव वर्तते यः सौ, तस्मात् सौ इत्यस्य अनुवर्तनं भवति। ततः सूत्रार्थः इत्थं फलति। कथं फलति कथयति इदमः इदो य स्यात्, नाम इदम् इति यः शब्दः वर्तते तस्य इद् इति यावान् भागः वर्तते, अम् इत्यस्मात् पूर्वम् इद् इति तत्र भागः भवति, तस्य ऐ स्यात्, नाम ऐ इति आदेशः स्यात् कदा, सौ पुंसि, यदा सुप्रत्ययः परतः भवति, परन्तु पुल्लिङ्गे एव एषा व्यवस्था भवति। कुतः, यतोहि सूत्रे एव तत्र पुंसि इति दृश्यमानम् अस्ति। समीचीनं कथयति इदमः इति कथयति अग्रे व्याख्याता। अत्र इदं शब्दस्य अवयवः यः इद् तस्य इत्यर्थः। सम्यक् कथयति अयं स इति स्थिते, अर्थात् एवं खलु, तत्र तर्हि इद् इत्यस्य स्थाने अय इति आदेशः जातः। का स्थितिः तर्हि लब्धा, अय अम्, इदम् इत्यत्र अम् यः अस्ति सः तथैव तिष्ठति, अय अम् अयं स् इति स्थितिः लभ्यते। कथयति इति स्थिते, नाम अयम् इति स्थिते सोर्लोपः इति उक्तं खलु। सोर्लोपः केन, हल्ङ्यादिना इति शेषः, हल्ङ्याभ्यो दीर्घात् सुदिस्य पृक्तं हल् इत्यनेन भवति। तर्हि किम् अवशिष्यते, अयम् इत्येतावदेव खलु अवशिष्यते। अतः इदं शब्दस्य प्रथमाविभक्तेः एकवचने पुंलिङ्गे इदं रूपम् अत्र अस्माभिः साधितम् अयम् इति। अस्माकं दिनचर्यायाम् इदम् इति शब्दस्य असकृतचर्चा क्रियते, प्रयोगः क्रियते, परन्तु अस्य रूपाणि यानि वर्तन्ते तेषां सिद्धिः कथं स्यात् इति तु अस्माभिः अत्र सुष्ठुतया प्रकरणे ज्ञातुं शक्यते एव। समीचीनम्। अग्रे कथयति सुलोपे प्रत्ययलक्षणमाश्रित्य मकारस्य अनुस्वारस्तु न। एवं किल, नाम सुप्रत्ययः यः वर्तते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययलक्षणत्वात् तत्र उपस्थितः भवति। अतः एव सुबन्तत्वात् पदान्तत्वमपि अस्य। कथयति मकारस्य अनुस्वारस्तु न,
अत्र विद्यमानः यः मकारः तस्य अनुस्वारविधानं तु न भवति। कुतः? मकारविधिसामर्थ्यात्, नाम मकारविधिः अत्र नाम विधानसामर्थ्यात् न भवति इति भावः। समीचीनं। परन्तु इदमपि स्मर्तव्यं, सुलोपस्य प्रत्ययलक्षणपक्षे एव इदं चिन्तनं। यदि तु वाक्ये वयं तत्र प्रयुज्यमानाः स्मः, वाक्ये अस्माभिः अयं प्रयोगः प्रयुज्यमानः यदि अस्ति, यथा अयं शङ्कराचार्यः उपविष्टः अस्ति, किमपि वाक्यं, तर्हि तत्र अयं शङ्कराचार्यः इत्यत्र मकारः मकारत्वेन लेखितुं न शक्यते, तस्य अनुस्वारेण एव भाव्यं। सम्यक्। अत्र प्रकृते प्रत्ययलक्षणे सति, नाम तर्हि मकारयुक्तं रूपमेव कदापि न स्यात् इति चेत् मकारविधानसामर्थ्यात् एव प्रकृते तत्र लुपं सुप्रत्ययम् आश्रित्य, प्रत्ययलक्षणत्वेन आश्रित्य मकारस्य अनुस्वारः न भवति। अन्यत्र तु अनुस्वारः भवितुम् अर्हति, तदेव अग्रे कथयन् अस्ति। अन्यथा अनुस्वारमेव विदध्यात्, एवं खलु। यदि अनुस्वारः एव अत्र अपेक्षितः स्यात् तर्हि इदमो मः इति न कथयेत्, इदमोऽनुस्वारः इति कथयति स्म। अग्रे कथयति, वर्णाश्रये नास्ति प्रत्ययलक्षणमिति निषेधः च। वर्णस्य आश्रये सति प्रत्ययलक्षणं न भवति। अत्र अनुस्वारविधानाय एकस्य वर्णस्य आश्रयः अपेक्षितः वर्तते, नाम मकारस्य स्थाने एव अनुस्वारः भविष्यति। अथवा एकं वर्णमाश्रित्य यत्र अस्माभिः विधिः क्रियमाणः भवति अथवा कार्यं क्रियमाणं भवति तत्रापि प्रत्ययलक्षणं नास्ति। अत्र एकं म वर्णमादाय एव खलु विधानं क्रियते, तस्यैव खलु अनुस्वारविधानं क्रियते। अतः वर्णाश्रयत्वम् अत्र अस्ति एव। अतः तत्र परिभाषा एका उच्यते, वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति। वर्णाश्रये सति प्रत्ययलक्षणत्वम् एव न भवति इति भावः। एवं खलु। अग्रे कथयति, अथ औजसादिषु विशेषमाः, नाम औजस् इत्यादिषु तत्र विशेषं कथयति। किं? तदाद्यत्वमिति मूले कथयति खलु, तदाद्यत्वं पररूपं च। औ प्रत्यये परतः प्रक्रियायाः आरम्भं कुर्वन्नस्ति व्याख्याता। नाम इदम् औ इति स्थिते, इदम् औ इति स्थिते त्यदादिनामः इति मस्य अकारः इत्यर्थः। एवं खलु। इदम् इत्यत्र मकारः यः वर्तते तस्य अकारः भवति। अत्र सुप्रत्ययः परतः नास्ति इति कृत्वा त्यदादिनामः इत्यस्य बाधोऽपि भवितुं नार्हति। एवं खलु। अतः इद औ पररूपत्वं मूले एव उक्तं खलु, पररूपत्वं च, अर्थात् इद औ इति स्थिते अतो गुणे इति अकारयोः एकं पररूपम् अकारः इत्यर्थः। नाम इद इत्यत्र दकारोत्तरवर्ती अकारः यः तदाद्यत्वेन लब्धश्च यः अकारः, अनयोः द्वयोः स्थाने परस्य रूपं भवति। परस्य रूपं किम्? अ इत्येव। पररूपम् अकारः इत्यर्थः। तर्हि कथयति अग्रे, इद औ इति स्थिते, नाम तर्हि किं लब्धम्? इद इति खलु लब्धं। कथयति, इद औ इति स्थिते, नाम अत्र अग्रिमं कार्यं, यतः इमौ इति प्रयोगः अपेक्षितः, अतः अग्रिमं कार्यमत्र उच्यमानं वर्तते, नाम दकारस्य मकारः कर्तव्यः। इद औ, इदौ इति तु सिद्धं, परन्तु ततः पूर्वम् अत्र दकारः यः वर्तते तस्य दकारस्य मत्वं विधेयं, नाम मकारादेशः कर्तव्यः। अतः तत्र सूत्रम् उच्यते, किं? दश्च इति।
तत्र दः इति प्रथमं पदं भवति षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं। च इति अव्ययपदं भवति। व्याख्याता कथयति इदमोमः इत्यनुवर्तते। इदमोमः इत्यस्य अनुवर्तनं भवति। दः इति षष्ठी, इदमोदकारस्य इति लभ्यते। इदम् इत्यस्य यः दकारः वर्तते तस्य इति अर्थः अत्र प्राप्तो भवति इति भावः। कथयति अष्टम आविभक्तौ इत्यतः किमुच्यते अतिव्यवहितम् अपि। अष्टम आविभक्तौ इत्यतः अतिव्यवहितमपि विभक्तौ इत्येतत् मण्डूकप्लुत्या अनुवर्तते। अर्थात् अष्टम आविभक्तौ इति सूत्रं तावत् समीपे नास्ति, पूर्वं पठितं वर्तते। कानिचन केभ्यश्चित् सूत्रेभ्यः पूर्वं पठितं वर्तते। तथापि तस्मात् विभक्तौ इति पदम् अत्र अनुवर्तते। कुतः? मण्डूकप्लुतिन्यायेन। मण्डूकप्लुतिन्यायश्च तत्र अस्माकं असकृत् श्रुतः भवति, अस्माभिः बहुधा श्रुतः वर्तते। सम्यक् कथयति इत्यतः अतिव्यवहितमपि, नाम समीपे नास्ति। तत्र बहूनां सूत्राणां मध्ये व्यवधानम् अस्ति। अस्तु, अग्रे आगच्छन्तु। तदोस्सस्सावनन्त्ययोः इत्यतः सौ इति तु सन्निहितमपि नानुवर्तते। तदोस्सस्सावनन्त्ययोः इति तु समीपे एव अस्ति, तथापि तस्य अत्र अनुवर्तनं न भवति। कुतः? सौ इदमो दस्याभावात्, नाम सुप्रत्यये परतः इदमः दकारः एव न लभ्यते। भोः, तस्य स्थाने तु इदो यपुंसि इत्यनेन अयादेशो जायते। अतः अतीव तत्र रुचिकरशैल्या सूत्रकारेण इमानि दिव्यानि सूत्राणि उपनिबद्धानि वर्तन्ते। समीचीनं। कथयति यस्सौ इत्यत्र सूत्रे सौ ग्रहणाच्च इति। एवं खलु? नाम यस्सौ इति उत्तरसूत्रं यद् वर्तते तत्र सौ इत्यस्य ग्रहणं कृतं वर्तते। नाम सौ परतः एव। एवं खलु? अतः सौ इत्यस्य अनुवर्तनेन प्रयोजनमेव नास्ति। यदा अग्रे तु सौ अस्ति, यस्सौ इत्यत्रापि सौ इति यद् गृहीतं तेनापि ज्ञायते यत् इतः गतसूत्रे सौ इत्यस्य अनुवर्तिनापेक्षिता आसीत्। अतः तदोस्सस्सावनन्त्ययोः इत्यनेन सौ इत्यस्य अनुवर्तनं न भवति। अतः पुनः अत्र सौ इत्यस्य अपेक्षा अस्ति। अतः यस्सौ इत्यत्र सौ इति पठनीयं पदम् इति भावः। तर्हि एतद्द्वयं कारणं भवति यस्मात्, नाम येन कारणेन प्रकृते सौ इत्यस्य अनुवर्तनं न भवति इति भावः। समीचीनम्। अग्रे कथयति तथा च नैव तदाह इदमो दस्य इत्यादिना मूलसूत्रार्थः द्रष्टव्यः। इदमः दस्य मः स्यात् विभक्तौ, नाम इदम् इत्यस्य यः दकारः वर्तते तस्य दकारस्य स्थाने मकारादेशः भवति। कदा? विभक्तौ, यदा विभक्तिः परतः भवति तदा। समीचीनं। कथयति तथा च इम औ, इद औ इति खलु स्थितिः आसीत्। अतः दकारस्य मकारः जातः। अतः इम औ इति स्थिते रामवद्रूपाणि इत्यत आह नैव सत्यं रामवद्रूपाणि इत्याह, नाम रामवद्रूपाणि अत्र भवन्ति इति भावः। सर्वाणि तु न परन्तु यत्र यत्र सर्वनामकार्यं नास्ति तत्र तत्र रामवद्रूपाणि वक्तुं शक्यन्ते। सम्यक्। इत्याह इमाविति मूले पश्यन्तु, इमौ, तदनन्तरम् इमे,
च रूपं वर्तते। सम्यक्। तर्हि अयम् इमौ इमे इति केवला प्रथमा सिद्धा वर्तते तावता इति अवधानं भवतु। तत्र द्विवचने इमम् इति रूपं भवति। इद अम् एतावन्तं कार्यं वयं जानीमः एव। अतः इमम् इति प्रयोगः भवति। तद् दश्च इत्यनेन दकारस्य मकारादेशः भवति। अन्यानि कार्याणि सर्वाणि पूर्वदेव, नाम अत्वं पररूपत्वं, तदाद्यत्वं पररूपत्वं, दस्य मत्वं, नाम दश्च इत्यनेन सूत्रेण दकारस्य स्थाने मकारादेशश्च। समीचीनम्। अतः इमम् इम अम् यथा रामम् इमम् इतिवत्। अपि च प्रथमाविभक्तिर्बहुवचने भवद्भिः तत्र अवधानं कृतं स्यादेव। इमे इत्यस्ति प्रयोगः। अतः तत्र जसि परतः तस्य स्थाने षि इति आदेशः भवति। ततः इमे इति प्रयोगः सिद्धः भवति इति भावः। समीचीनम्। ततः तत्र द्विवचने, नाम द्वितीयविभक्तेः एकवचने इमम् इति साधितमेव, द्विवचने इमौ इति, बहुवचने रामान् इतिवत् इमान् इति प्रयोगः। सम्यक्। इदानीं प्रथमासाधिता सम्बोधनप्रथमाविषये अत्र किञ्चित् स्पष्टतां कुर्वन्नस्ति ग्रन्थकारः। किं कथयन्नस्ति? त्यदादेः सम्बोधनं नास्ति इति मूले उक्तं खलु। त्यदादेः सम्बोधनं नास्ति, एवं खलु। त्यदादिगणपठितेभ्यः शब्देभ्यः सम्बोधनं नास्ति। नास्ति नाम प्रयोगः नास्ति, तदेव कथयति। प्रचुरप्रयोगादर्शनादिति भावः। नाम तथा पर्याप्तः प्रयोगः न दृश्यते, एवं खलु। कथयति नन्वेवं सति तदोस्ससावनन्त्ययोः इति सूत्रे हे सा इति भाष्यविरोधः, एवं खलु। नाम त्यदादेः सम्बोधनमेव नास्ति इति यदि कथयति तर्हि तदोस्ससावनन्त्ययोः इत्यत्र तु त्यदादिगणे पठितस्य तद् इति शब्दस्यापि सम्बोधनं कृतं दृश्यते। कथं? हे सा, यथा हे राम हे सा इति भाष्यविरोधः स्यात्। इत्यतः आह उत्सर्ग इति। मूले उक्तम् इत्युत्सर्गः नाम प्रायिकम् इत्यर्थः। नाम सम्बोधनं नास्ति इति प्रायिकं, नाम प्रायशः, नाम बाहुल्येन। सर्वथा नास्ति इति तु नास्ति। त्यदादिनां सर्वथा सम्बोधनमेव नास्ति इति तु नास्ति, एवं खलु इति अत्र प्रतिपादितं वर्तते। अतः बहवः शङ्कां कुर्वन्ति, किं भोः नास्ति इत्यत्र नियमः कः इति चेत् नियमः यः कोऽपि नास्ति। भवन्तः साधयितुं शक्नुवन्ति चेत् भवन्ति, सम्बोधने अपि रूपाणि साधयितुं शक्यन्ते, क्लेशो नास्ति। परन्तु अनभिधानात् तत्र सम्बोधनरूपाणि नोच्यन्ते, न च कथ्यन्ते। अनभिधानं नाम प्रयोगः नास्ति, विरलः प्रयोगः, प्रचुरः प्रयोगः नास्ति, विरलः एव प्रयोगः अस्ति, क्वचित् क एव दृश्यते। भाष्ये तत्र प्रयुक्तं वर्तते, परन्तु वाङ्मये क्व प्रयुक्तं वर्तते? नाम भाष्यमपि यद्यपि वाङ्मयमेव, भाष्ये अपि कस्मिन् विचारे प्रयुक्तं वर्तते इति तु द्रष्टव्यम्। तथापि न भवति इति अपि वक्तुं न शक्नुमः, यतोहि सूत्रकारस्यापि तादृशः निषेधः तत्र यः कोऽपि नास्ति, एवं खलु। अग्रे कथयति तादावचि विशेषमाह इति, एवं खलु। नाम तादिषु परतः, नाम
टा इति विभक्तितः आरभ्य अजादिविभक्तयः याः सन्ति ताः यदा परतः भवन्ति तत्र विशेषः उच्यमानः वर्तते। सम्यक्। तर्हि तत्र तृतीया विभक्तिः अस्ति, इदं शब्दः भवति, ततः परतः टा इति प्रत्ययः भवति, तस्य आ इति अवशिष्यते इति वयं जानीमः। अतः अस्याम् अवस्थायां तत्र सूत्रम् आरभ्यते अनाप्यकः इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति अन्। व्याख्यातारं पश्यन्तु, सः पदच्छेदं कथयन् अस्ति। अन् आपि अकः इति छेदः। प्रथमं पदं भवति अन्, प्रथमान्तं भवति। द्वितीयं पदं भवति आपि इति सप्तम्यन्तं पदं भवति, आपि इत्यस्य सप्तम्यन्तं। तृतीयं पदं भवति अकः, तत् षष्ठ्यन्तं भवति, अक् इत्यस्य षष्ठ्यन्तं। त्रिपदमिदं सूत्रमिति कथयति। आहत्य अस्मिन् सूत्रे त्रीणि पदानि। नैव, व्याख्यात्रा एव उक्तं खलु, अन् आपि अकः, नाम त्रीणि पदानि अत्र वर्तन्ते। अग्रे उच्यते, नाम अकः इत्यस्य पदच्छेदः अत्र उच्यते। व्याख्यात्रा उच्यते, न विद्यते क यस्य सः अक्, एवं खलु, तस्य अकः ककाररहितस्य इत्यर्थः। अकः इत्यस्य कोऽर्थः? ककाररहितस्य इत्यर्थः। अग्रे कथयति, इदमोमः इत्यतः इदमः इति, इदोयि पुंसि इत्यतः इद इति चानुवर्तते, अष्टन आविभक्तौ इत्यतः विभक्तौ इति। नाम एतावन्तः शब्दाः, एतावन्ति पदानि अत्र अनुवृत्य अस्माकं कृते लभ्यन्ते, अथवा एतत् सूत्रस्य क्षेत्रे ते आगच्छन्ति, तानि पदानि आगच्छन्ति। कथयति, तदाह अककारस्य इत्यादिना, मूले पश्यन्तु, अककारस्य इदमः अन् स्यात् आपि विभक्तौ। तदेव कथयति, आपि इत्यनेन टाप् डाप् चापां ग्रहणं न, नाम अत्र आप इत्यनेन आप इत्यस्य सप्तमी वर्तते, अतः स्त्रीप्रत्ययप्रकरणे टाप् डाप् चाप् इत्येते ये प्रत्ययाः विहिताः वर्तन्ते, तेषां तु अत्र ग्रहणं न भवति। एवं खलु इत्याह। अतः कथयति आबित्यादिना, मूले पश्यन्तु, इदो अन् स्यात् आपि विभक्तौ इत्युक्तम्। कथयति, टा इत्याकारम् आरभ्य इत्यर्थः। नाम टाप् इति प्रत्याहारः वर्तते तत्र। टा इत्यतः आरभ्य सुप् इत्यस्य प इति यः वर्तते, टाप्, ते प्रत्ययाः अत्र अन्तर्भवन्ति। नाम सुवौजस् अम् औट् शस् एतान् विहाय, तत्रापि अजादयः ये भवन्ति तेषामेव, नैव, अत्र अजादिप्रसङ्गः नास्ति। आपि विभक्तौ इत्येव उक्तम्। अपि च विभक्तौ इत्यपि अस्ति खलु, स्त्रियां तावत् टाप् चाप् डाप् एते वर्तन्ते, तेषां तु विभक्तिः इति संज्ञा नास्ति, ते तु स्त्रीप्रत्ययाः भवन्ति ते तु। तदेव कथयति, टा इत्याकारम् आरभ्य इत्यर्थः। अग्रे कथयति, विभक्तौ इत्यनुवृत्तिसामर्थ्यात् न टावादिग्रहणमिति भावः। तदेव विभक्तौ इति कथितं खलु, अतः टावादयः ये वर्तन्ते तेषां ग्रहणमत्र न भवति इति। तदेव मूले एव उक्तम् अस्ति, प्रत्याहारस्य विषयः मूले एव उक्तः वर्तते। कः? आप् इति टा इत्यारभ्य सुपः पकारेण प्रत्याहारः इति। अतः अत्र टाप् इति श्रुत्वा भवन्तः स्त्रीप्रत्ययप्रकरणे पठितं टापं मा चिन्तयेयुः इति काचित् स्पष्टता ग्रन्थकारेण अत्र स्वयमेव मूले कृता वर्तते। इत्येवम् अद्यतनपाठम् अत्रैव उपसंहरामः वयं। तत्र
मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 11 पाठः एषः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।